श्रीवासुदेव विमलामृतदामवासं नारायणं नरकतारणनामधेयं श्यामं स्थितं द्विभुजमेव चतुर्भुजं च त्वं भक्तिधर्मतनयं शरणं प्रपद्ये। शिक्षात्रमत्र निजभक्तिमतां नराणाम् एकान्तधर्ममखिलं परिशीलयन्तम् अष्टाङ्गयोगकलनाश्च महाव्रतानि त्वं भक्तिधर्मतनयं शरणं प्रपद्ये। श्वासेन साकमनुलोमविलोमवृत्त्या स्वान्तर्बहिश्च भगवत्युरुदानिजस्या पूरे गतगतजलाम्बुदिनोपमेयं त्वं भक्तिधर्मतनयं शरणं प्रपद्ये। स्वामिनारायण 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 स्वामिनारायण।